चंद्रे धनुराशि श्री सूर्य ऋषभ राशि देवराज पुण्यथा यथा राशि श्री एवं ग्रहण विशेष विशेषताय शुभ पुण्य मम आत्मना स्मृती स्मृती पुराणोक्त वेदोक्त उन्नयनल प्राप्तार्थम नमः सकल पुतुम्बानाम प्राप्त लक्ष्मी प्राप्तार्थम प्राप्त लक्ष्मी चिरकाल सुरक्षार्थम सकल पुतुम्बानाम आदि व्याधि जरा जरा पीड़ा पीड़ा केश केश कष्ट कष्ट त्रास त्रास निवारणार्थम आदि भौतिक आध्यात्मिक त्रिविध त्रिविध तापोपौरवम चतुर्विध चतुरविध चतुरविध पुरुषार्थं सकल कुटुंब, मध्य परस्पर प्रेम वृद्धिंगत तथा स्थिर द्रव्य प्राप्त आदि आयु प्राप्ति सकल इष्ट कामना प्राप्त वने कामना सिद्ध्यर्थ

ಪರಿಕ್ರಮಾ ನರ್ಮದ ನರ್ಮದಾ ನರ್ಮದಾ ಮಯ್ಯ ಉತ್ತರ ಕಟೆ ನೇಮಾವರ ಕೇತ್ರೆ ನರ್ಮದ ಮಯ್ಯ ಮಯ್ಯ ಅದಿ ಪವಿತ್ರ ಸ್ಥಾನೇ ನಾಭಿ ನಾಭಿ ಸ್ಥಾನೇ ಆದ್ಯ ದಿನ ರಾತ್ ಸ್ವರ್ಣೀಯ ಆದರಣೀಯ ಅನೇಕ ಅನೇಕ ಪರಿಕ್ರಮಾ वासी माधव, माधव गुरुजी सान्निध्ये नर्मदा मय्या प्रात, प्रात पूजनञ्च अहम् अहम, करिष्ये गणाधिपते न विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्गीताय नागाणनाय सज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते नर्मदमय अक्षदावयच नर्मदा विदमे मेकल्कन्याय धीमेदया आर्ती उत्पत्तीलावचे धूपं अग्रहापया नैवेद्यम समर्पयामि <coughs> तर म्हणजे आपण हा संकल्प म्हणजे सगळं मागतोय बरं का की नर्मदा माई आम्हाला हे पाहिजे ते पाहिजे ते पाहिजे तर बऱ्याच वेळा असा प्रश्न विचारला जातो की व मागायची काय करायचे देवाला सगळं आहे पण तसं नाही मागायला लागतं तर असं म्हटलंय की ज्ञानेश्वरांनी पूर्ण ज्ञानेश्वरी लिहिल्यानंतर पण मागितलं तर काय मागतो त्याच्यावरती अवलंबून आहे देवा म्हणजे ज्ञानेश्वरांनी सगळे जगासाठी माग मागितलेलं आहे आता विश्वात्मक केंद जाणे खडे साखरेचा नैवेद्य दाखवायचा आहे पाणी पाणि आहे नाभ्या आसीदन्तरिक्षेष्णोद्य समवर्तता पद्या भूमिर्दिशा श्रोत्रा तथा लोकाल्पयिन् ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा इदं ब्रह्मणे ब्रह्मणेन माहा शर्कराखण्डखाद्यानि दहिक्षीर्घृतानि आहारं भक्ष्यं भोज्यञ्च नैवेद्यं प्रतिगृह्यताम् पूर्णमिदः पूर्णात् पूर्णमुष्यते पूर्णस्य पूर्णमादाय पूर्णमेवाय शिष्यते आरती सगळ्यांनी सज्ज व्हा श्री शिवानंद शिवानन्दस्वामिकृ नर्मदा आरती ॐ जय जगदानन्दी मैया जय आनन्दकन्दी ब्रह्मा हरिहर शङ्करे पाल आरघ तुमवरदाय भद्रिना व पदं चण्डी भोमैया अभिभव पदं चण्डी Thank uh you. -huh.

जय जगदानन्दी शिर्डि माधे पण्डरपुर ीन दिव्य सम्प्रदायकोमलोकारीर्घनायकच्छ नक्रचक्र चक्रवाक शर्मदे त्वरीयपाद पङ्कजं नमामि देवि नर्मदे महागभीर नीरपूरपापभूतभूतलमस्तपादक

सुवीक्षितं यदा रुकुन्दो न सौनकासुरारिदे वि सर्वदा पुनर्भवाधि जन्मसं भवादि दुःखवर्मदे त्वदीयपादपङ्कजं नमामिवि नर्मदे अलक्ष लक्षरामरा सुराधिपूजित सुलक्ष धीर धीरलक्षल शकूजितम् वशिष्येष्ठदकल्पमादिशर्वदे त्वरीय पारपङ्कजं नमामि देवि नर्मदे सनत्कुमार नाचिकेशकस्य मादिषट्पदे धृतं स्वकेयमानसे सुनार षट्पदे रविन्दुरन्ति देव देवराज कर्म शर्वदे पङ्कजं नमामि देवि नर्मदे लक्ष लक्ष लक्षपापलक्ष्यसारसायुधं तधस्तु जीवजन्तु तन्तु भुक्तिमुक्तिनायकं विरचि विष्णुशङ्करस्वीयनामवर्मदे त्वदीयपादपङ्कजं नमामि देवि नर्मदे अहङ्कृतस्वरस्वृतं महेश केश जानटे किरातशोकवाडवेषु पण्डितेश नटे धुरन्तपापकापहारि सर्वजन्तु सर्वरे त्वदीयपादपङ्कजं नमामि देवि नर्म दे नर्वदाष्टकम् त्रिकालमे ये सदा पठन्त ये निरन्तरं न यान्ति दुर्गति कदा सुलभ्य देह दुर्लभम् महेश नाम गौरवम् पुनर्भवान वै नर विलोकयन्ति गौरवान् सविन्धुसिन्धु स्वस्कर पापजातक हारिवारिसंयकं कृतान्तधूतकालभूतवीरिहारिवर्मदे तदीय तो दे। पाद पंकज नमा दे नर्मदेजित्राप तो जातक संयुत काल भूत भीति वर्मदे तदीय तो पाद पंकज नमा देवी नर्मदे तदीय तो पाद पंकज नमा देवी नर्मदे तदीय पाद पंकज नमा देवी नर्मदे नमा देवी नर्मदे नमा मात नर्मदे नमा देवी नर्मदे नमा नर्मदे नमा देवी नर्मदे नमा नर्मदे पार पंकज नमा देवी नर्मदे प्रदक्षिणा करून घ्या या ठिकाणी कानि पापा आणि जन्मान तानि स्थानि तानि मनुष्यानि प्रदक्षिणां पदे पदे अन्यथा शरणं नास्ति त्वमेव शरणम् कारणे कारण्यभावेन रक्ष रक्ष परमेश्वर नर्मदा आरती देवाभिवन्दनम् आत्माभिवन्दनं प्रतिवन्दनं नर्मदमयलार्ति द्य गणपति बप्पा रुद्राक्षनार्ति द्य स्वतार्तिध्या देवाभिवन्दनम् आत्माभिवन्दनं प्रतिवन्दनम् अक्षरा घ्या हरिः ॐ यज्ञेन यज्ञमयि यन्तदेवासानि धर्माणि प्रथमान्यासन् हे हनाकं महिमानः महिमानहासचन्द्रयत्र पूर्वे साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसय साहिने नमो वयं श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु

भग मृत परिवेषार्यासंग्रहे आयुष्य तम प्रिय विश्व देवास् सदंताय विमहे वक्रदुंडा धीमहे ओम महालक्ष्मी चमहे विष्णुपत्नी चीमहे तन्नो लक्ष्मी प्रचोदया ओम तत्पुरुषाय विमे महादेवाय धीमहे रुद्र ओम हंस हंसाय विद्महे परम हंसाय धीमहे तन्नो सद्गुरु प्रचोदयात् ओम नर्मदाय विद्महे मेघलन्याय धीमहे तन्नो रेवा प्रचोदयात् मन्त्रपुष्पाञ्जलिं समर्पयामि नमः यानि कानि च पापाणि जन्मान्तकृतानि स्थानि स्थानि वलिष्यानि प्रदक्षिणां पते पते अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारण्यभावेन रक्ष, रक्ष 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 परमेश्वर मन्त्रिहीनम् क्रियाहीनं भक्तिहीनं सुरेशम् आगतां सुख सम्पत्ति पुण्यहंसो दर्शनात् पुण्य हन्तो दर्शनात् पुण्य हंसो दर्शनात् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितं विहितं वा सर्वमे तत् जय जय कर्णाधे

काल वही रोष था। हरि ही ओम ओम दिव्य राज्य से विमान पावनाधि पंक्यम

उत्ति उत्ति नायकं प्रशस्त चारु ैवतं निरञ्जनं मृदुदर्पनाशनं करालदृष्टमोक्षणं काशिकापुराधिनाथ कालम् अष्टमासीन्यकोशन्दति दृष्टिपाप नष्टपापजालमुग्धशासनम् अष्टसिद्धिदायकं कपालमादिकन्दनं काशिकापुरादिना भूतसङ्गनाय तं विशालकीर्तितम्पपुण्यपापशोधसंविधं विजय मार्गगोविन्दं पुरातनं जगद्पति काशिकापुराधिनाथकाय भैरवं कालभैरवाष्टदं पठिन्त हे मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम्

महलक्ष्मी महासरस्वती राजराजेश्वरी आयता श्री अम्बा मी जय श्री अम्बा मता की जय श्री अम्बा मता की जय भारत मता की जय नर्मदा भार जय शिवाजी महाराज की जय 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 भवानी जय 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 भवानी जय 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 शिवाजी छत्रपति शिवाजी महाराज की जय नर्मदे なるほどね。